हरिः ॐ। पञ्चमोऽध्यायः। अथातः कुष्ठनिदानं व्याख्यास्यामः इति हस्माः भगवानात्रेयः। सप्तद्रव्याणि कुष्ठानां प्रकृतिर्विकृतिमापन्नानि भवन्ति। तद्यथा त्रयो दोषा वातपित्तश्लेष्माणः प्रकोपणविकृताः, दूष्याश्च शरीरधातवस्त्वङ्मांसशोणितलसीकाश्चतुर्धा दोषोपघातविकृता इति। एतत् सप्तानां सप्तधातुकमेवङ्गतमा जननं कुष्ठानाम् अतः प्रभवाण्यभिनिर्वर्तमानानि केवलं शरीरमुपतपन्ति। न च किञ्चिदस्ति कुष्ठमेकदोषप्रकोपनिमित्तम्। अस्ति तु खलु समानप्रकृतीनामपि कुष्ठानां दोषांशांशविकल्पानुबन्धस्थानविभागेन वेदनावर्णसंस्थानप्रभावनामचिकित्सितविशेषः स सप्तविधो अष्टादशविधो अपरिसङ्ख्येयविधो वा भवति। दोषा हि विकल्पनैर्विकल्प्यमाना विकल्पयन्ति विकारान् अन्यत्रासाध्यभावात्। तेषां विकल्पविकारसङ्ख्याने अतिप्रसङ्गमभिसमीक्ष्य सप्तविधमेव कुष्ठविशेषमुपदेक्ष्यामः। इह वातादिषु त्रिषु प्रकुपितेषु त्वगादींश्चतुरः प्रदूषयत्सु वातेऽधिकतरे कपालकुष्ठमभिनिर्वर्तते। पित्ते तु औदुम्बरं, श्लेष्मणि मण्डलकुष्ठं, वातपित्तयोर्ऋष्यजिह्वं, पित्तश्लेष्मणोः पुण्डरीकं, श्लेष्ममारुतयोः सिद्ध्मकुष्ठं, सर्वदोषाभिवृद्धौ काकणकमभिनिर्वर्तते। एवमेष सप्तविधः कुष्ठविशेषो भवति। स चैष भूयस्तरतमतः प्रकृतौ विकल्प्यमानायां भूयसीं विकारविकल्पसङ्ख्यामापद्यते। तत्रेदं सर्वकुष्ठनिदानं समासेनोपदेक्ष्यामः। शीतोष्णव्यत्यासमनानुपूर्व्योपसेवमानस्य तथा सन्तर्पणापतर्पणाभ्यवहार्यव्यत्यासं मधुपाणितमत्स्यलकुचमूलककाकमाचीः सततम् अतिमात्रमजीर्णे च समश्नतः चिलिचिमं च पयसा हायनकयवकचीनकोद्दालककोरदूषप्रायाणि चान्नानि क्षीरदधितक्रकोलकुलत्थमाशातसी कुसुम्भस्नेहवन्ति एतैरेवातिमात्रं सुहितस्य च व्यवायव्यायामसन्तापानत्युपसेवमानस्य भयश्रमसन्तापोपहतस्य च सहसा शीतोदकमवतरतः विदग्धं च आहारजातमनुल्लिख्य विदाहीन्यभ्यवहरतः छर्दिं च प्रतिघ्नतः स्नेहांश्च अतिचरतः त्रयो दोषाः युगपत्प्रकोपमापद्यन्ते। त्वगादयश्चत्वारः शैथिल्यमापद्यन्ते। तेषु शिथिलेषु दोषाः प्रकुपिताः स्थानमधिगम्य सन्तिष्ठमानास्तानेव त्वगादीन् दूषयन्तः कुष्ठान्यभिनिर्वर्तयन्ति। तेषाम् इमानि पूर्वरूपाणि भवन्ति। तद्यथा अस्वेदनमतिस्वेदनं, पारुष्यमतिश्लक्ष्णता, वैवर्ण्यं, कण्डूर्निस्तोदः, सुप्ततापरिदाहः, परिहर्षो लोमहर्षः, खरत्वमूष्मायणं, गौरवं, श्वयथुर्वीसर्पागमनमभीक्ष्णं च काये कायच्छिद्रेषूपदेहः, पक्वदग्धदष्टभग्नक्षतोपस्खलितेष्वतिमात्रं वेदना स्वल्पानामपि च व्रणानां दुष्टिरसंरोहणं चेति। ततोऽनन्तरं कुष्ठान्यभिनिर्वर्तन्ते। तेषामिदं वेदनावर्णसंस्थानप्रभावनामविशेषविज्ञानं भवति। तद्यथा रूक्षारुणपरुषाणि विषमविस्तृतानि खरपर्यन्तानि तनून्युद्धृतबहिस्तनूनि सुप्तवत्सुप्तानि हृषितलोमाचितानि निस्तोदबहुलान्यल्पकण्डूदाहपूयलसीकान्याशुगतिसमुत्थानान्याशुभेदीनि जन्तुमन्ति कृष्णारुणकपालवर्णानि च कपालकुष्ठानीति विद्यात्। ताम्राणि ताम्रखररोमराजीभिरवनद्धानि बहलानि बहुबहलपूयरक्तलसीकानि कण्डूक्लेदकोथदाहपाकवन्त्याशुगतिसमुत्थानभेदीनि ससन्तापक्रिमीणि
पक्वोदुम्बरफलवर्णान्यौदुम्बरकुष्ठानीति विद्यात्। स्निग्धानि गुरूण्युत्सेधवन्ति श्लक्ष्णस्थिरपीतपर्यन्तानि शुक्लरक्तावभासानि शुक्लरोमराजी सन्तानानि बहुबहलशुक्लपिच्छिलस्रावीणि बहुक्लेदकण्डूक्रिमीणि सक्तगतिसमुत्थानभेदीनि परिमण्डलानि मण्डलकुष्ठानि विद्यात्। परुषाण्यरुणवर्णानि बहिरन्तश्यामानि नीलपीतताम्रावभासान्याशुगतिसमुत्थानान्यल्पकण्डूक्लेदक्रिमीणि दाहभेदनिस्तोदपाकबहुलानि शूकोपहतोपमवेदनान्युत्सन्नमध्यानि तनुपर्यन्तानि कर्कशपिडकाचितानि दीर्घपरिमण्डलान् ऋष्यजिह्वाकृतीनि ऋष्यजिह्वानीति विद्यात्। शुक्लरक्तावभासानि रक्तपर्यन्तानि रक्तराजी सिरासन्ततान्युत्सेधवन्ति बहुबहलरक्तपूयलसीकानि कण्डूक्रिमिदाहपाकवन्त्याशुगतिसमुत्थानभेदीनि पुण्डरीकपलाशसङ्काशानि पुण्डरीकाणीति विद्यात्। परुषारुणानि विशीर्णबहिस्तनून्यन्तस्निग्धानि शुक्लरक्तावभासानि बहून्यल्पवेदनान्यल्पकण्डूदाहपूयलसीकानि लघुसमुत्थानान्यल्पभेदक्रिमीण्यलाबुपुष्पसङ्काशानि सिद्मकुष्ठानीति विद्यात्। काकणन्तिकावर्णान्यादौ पश्चात्तु सर्वकुष्ठलिङ्गसमन्वितानि पापीयसा सर्वकुष्ठलिङ्गसम्भवेनानेकवर्णानि काकणानीति विद्यात्। तान्यसाध्यानि साध्यानि पुनरितराणि तत्र यदसाध्यं तदसाध्यतां नातिवर्तते। साध्यं पुनः किञ्चित् साध्यतामतिवर्तते कदाचिदपचारात्। साध्यानि हि षट् काकणकवर्ज्यान्यचिकित्स्यमानान्यपचारतो वा दोषैरभिष्यन्दमानान्यसाध्यतामुपयान्ति। साध्यानामपि ह्युपेक्ष्यमाणानां त्वङ्मांसशोणितलसीका कोथक्लेदसंस्वेदजाः कृमयो अभिमूर्च्छन्ति। ते भक्षयन्तस्त्वगादीन् दोषाः पुनर्दूषयन्त इमानुपद्रवान् पृथक् पृथक् उत्पादयन्ति। तत्र वातः श्यावारुणवर्णं परुषतामपि च रौक्ष्यशूलशोषतोदवेफतु हर्षसङ्कोचायासस्तम्भसुक्तिभेदभङ्गान् पित्तं दाहस्वेदक्लेदकोथस्रावपाकरागान् श्लेष्मात्वस्य श्वैत्यशैत्यकण्डूस्थैर्यगौरवोत्सेधोपस्नेहोपलेपान् कृमयस्तु त्वगादींश्चतुरः शिराः स्नायूश्चास्तीन्यपि च तरुणान्याददते। अस्यां चैव अवस्थायामुपद्रवाः कुष्ठिनं स्पृशन्ति। तद्यथा प्रस्रवणमङ्गभेदः पतनान्यङ्गावयवानां तृष्णाज्वरातीसारदाहदौर्बल्यारोचकाविपाकाश्च तथाविधमसाध्यं विद्यादिति। भवन्ति चात्र साध्योऽयमिति यः पूर्वं नरो रोगमुपेक्षते स किञ्चित्कालमासाद्य मृत एवावबुध्यते। यस्तु प्रागेव रोगेभ्यो रोगेषु तरुणेषु वा भेषजं कुरुते सम्यक् सचिरं सुखमश्नुते। यथा ह्यल्पेन यत्नेन छिद्यते तरुणस्तरुः स एवातिप्रवृद्धस्तु छिद्यतेति प्रयत्नतः। एवमेव विकारोऽपि तरुणः साध्यते सुखं विवृद्धः साध्यते कृच्छ्रादसाध्यो वापि जायते। तत्र श्लोकः संख्याद्रव्याणि दोषाश्च हेतवः पूर्वलक्षणं रूपाण्युपद्रवाश्चोक्ताः कुष्ठानां कौष्ठिके पृथक् इत्यग्निवेशकृते तन्त्रे चरकप्रतिसंस्कृते निदानस्थाने कुष्ठनिदानं नाम पञ्चमोऽध्यायः। हरिः ओम्।